ॐ पीताम्बरः पीतवपुः किरीटी चतुर्भुजो देवदुःखापहर्ता धर्मस्य धृक्सोमसुतः सदा मे सिंहाधिरूढो वरदो बुधश्च। प्रियङ्गुकनकश्यामं रूपेणा प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं नमामि शशिनन्दनं। सोमसुनुर्बुधश्चैव सौम्यः सौम्यगुणान्वितः सदा शान्ता सदा क्षेमो नमामि शशिनन्दनम्। उत्पातरूपी जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधं। शिरीषपुष्पसङ्काशं कपिलीशो युवा पुनः सोमपुत्रो बुधश्चैव सदा शान्तिं प्रयच्छतु। श्यामः शिरालश्च कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यमरूपधृक्स्यादाताम्रनेत्रो द्विजराजपुत्रः। अहो चन्द्रासुतश्रीमन् माघधर्मासमुद्भवः अत्रिगोत्रश्चतुर्बाहु खड्गखेटकधारकः गदाधरो नृसिंहस्थ स्वर्णनाभो समन्वितः केतकीद्रुमपत्राभः इन्द्रविष्णुप्रपूजितः। ज्ञेयो बुधः पण्डितश्च रोहिणेयश्च सोमजः कुमारो राजपुत्रश्च शेषवे शशिनन्दनः गुरुपुत्रश्च तारेयो विबुधो बोधनस्तथा सौम्यः सौम्यगुणोपेतो रत्नदानफलप्रदा। एतानि बुधनामानि प्रातः काले पठेन्नरः बुद्धिर्विवृद्धतां याति बुधपीडा न जायते। बुधपीडा न जायते। बुधस्तोत्रं सम्पूर्णम्।